नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः एकविंशतितमः श्लोकः अहमत्र पठामि। ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तोऽनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः। अथ श्लोकस्य अस्य पदच्छेदः। ये मे मदम् इदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तः अनसूयन्तः मुच्यन्ते ते अपि कर्मभिः। अनन्तरं श्लोकस्य अन्वयः। ये मानवाः मे इदं मदं श्रद्धावन्तः अनसूयन्तः नित्यम् अनुतिष्ठन्ति ते अपि कर्मभिः मुच्यन्ते। अन्ते श्लोकस्य अस्य सारांशस्य। ये मनुष्याः सर्वाणि कर्माणि मयि समर्प्य श्रद्धया अनसूयया च माम् अनुसरति ते मानवाः कर्मबन्धनात् मुच्यन्ते। एषः एव श्लोकस्य सारांशः। धन्यवादः।